ॐ नमः शिवाय। वैकुंठ चतुर्दशी वो दुर्लभ दिन जब स्वयं भगवान विष्णु और भगवान शिव एक दूसरे की आराधना करते हैं। यह केवल विष्णु पूजन का पर्व नहीं बल्कि हरि और हर के एकत्व का दिव्य क्षण है। इस पावन अवसर पर सुने हरिहर स्तोत्र, जो जीवन के हर द्वंद्व को मिटाकर भक्त को हरि हर के संगम की अनुभूति कराता है। तो आइए प्रारंभ करते हैं इस दिव्य स्तोत्र पाठ को। श्री हरिहर स्तोत्रम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां संकटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन यो विमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः, यत्र शम्भुः तत्र हरिः। एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत्। भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां संकटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन यो विमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः, यत्र शम्भुः तत्र हरिः। एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत्। भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां संकटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ। विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखं। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवं। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः यत्र शम्भुः तत्र हरिः एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत् भवबन्धविनाशार्थं भजेतां हरिमीश्वरं। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखं। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवं। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः यत्र शम्भुः तत्र हरिः एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत् भवबन्धविनाशार्थं भजेतां हरिमीश्वरं। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखं। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवं। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः यत्र शम्भुः तत्र हरिः एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत् भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः यत्र शम्भुः तत्र हरिः एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत् भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः यत्र शम्भुः तत्र हरिः एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत् भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः, यत्र शम्भुः तत्र हरिः। एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत्। भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः, यत्र शम्भुः तत्र हरिः। एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत्। भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः, यत्र शम्भुः तत्र हरिः। एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत्। भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्। नमो हरिहरे नित्यं विश्वेशं विश्वपालकौ भक्तानां सङ्कटं छित्त्वा यौ तिष्ठतः सदा ध्रुवौ। एकरूपौ द्विरूपौ च नित्यानन्दौ सनातनौ विष्णुरूपी हरश्चैव हरिरूपी महेश्वरः। जगदुत्पत्तिकर्तारौ पालकौ संहरौ विभु नमामि त्वां हरिहरौ कारणं परमं विभो। विष्णुं हरिं महेशं च यः पश्यति समं नरः स तस्य जीविते नित्यं लभते परमं सुखम्। हरिर्हरं महेशं च भेदेन योऽभिमन्यते न तस्य सिद्धिः संसारं पुनरावर्तते ध्रुवम्। हरिः शिवौ हरिश्चैव विष्णुरेकः सनातनः तयोः कीर्तनमात्रेण पापं नश्यति तत्क्षणात्। यत्र विष्णुः तत्र शम्भुः यत्र शम्भुः तत्र हरिः एकत्वं यो न जानाति स जीवति निरर्थकम्। हृदयेत् भवता पवित्रं नाम संश्रयेत् भवबन्धविनाशार्थं भजेतां हरिमीश्वरम्। हरिहरौ नमस्कृत्य स्तोत्रमेतद्विवेकिनः पठन्ति श्रद्धया नित्यं ते यान्ति परमं पदम्।